ॐ श्रीगणेशाय नमः प्रणम्यं देवं गौरीपुत्रं विनायकं भक्तासंस्मरे नित्यं मायुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं पृष्ठपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं तुम्रवर्णं तथाष्टमं नवमं भागचन्द्रं च दशमंतोऽपि नायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यं यः पठिन्नरः न च विघ्नाभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद् गणपतिस्तोत्रं षड्भिमार्षे फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टेभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भगत्सर्वा गणेशस्य प्रसादतः